ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहृदिपन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र भुवादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 46 पाठः गतपाठः प्रवृत्तः। अस्मिन् 46 पाठे तत्र सर्वादौ एधधातोः आशीर्लिङ्लकारस्य एधिषीयास्ताम् एधिषीध्वम् इत्यादीनि रूपाणि साधितानि। ततश्च तत्र आत्मनेपदेष्वनतः इति यत्सूत्रं तत्सूत्रम् अस्माभिः पठितम्। अस्य सूत्रस्य तत्र अर्थः दृष्टः। अनकारात् परस्य आत्मनेपदेषु झस्य अत् इति आदेशः स्यात्। तत्र ऐधिषत्, ऐधिष्ठाः, ऐधिषाथाम् इत्यादीनि रूपाणि साधितानि। अस्य सूत्रस्य आरम्भात् पूर्वमपि यद्यपि प्रथमपुरुषस्य रूपद्वयं लुङ्लकारे साधितम् ऐधिष्ठ ऐधिषाताम् इत्येवं, तदनन्तरं मध्यमपुरुषस्य बहुवचने इणशीध्वं लुङ्लिडान् धोङ्गात् इति सूत्रम् अस्माभिः यत् पठितं तत्र ऐधिध्वम् इत्यत्र धकारस्य ढत्वं नाम मूर्धन्यत्वं विहितम्। अत्रापि ऐधिष्ठ्वम् इति रूपं साधितं। तत्र मतभेदं पुरस्कृत्य अपरमपि रूपम् अत्र दृष्टं धकारयुक्तमेव। तदर्थं तत्र मूले एव उक्तं यत् तत्र इडभिन्नः एव इण इह गृह्यते इति मते तु ऐधिध्वं न, इण अत्र इडभिन्नः एव अस्माभिः स्वीक्रियते। इड्रूपः इण तु अत्र न स्वीक्रियते इण प्रत्याहारेण, नाम इणशीध्वं लुङ्लिडान् धोङ्गात् इत्यत्र इति ये कथयन्ति तेषां मते तु अत्र मूर्धन्यत्वं न भवति, ढकारः तथैव तिष्ठति, ऐधिध्वम् इति रूपं भवति। एवं रीत्या द्विविधयोः अनयोः रूपयोः तत्र नाम ढकारस्य धकारस्य च, नाम ढत्ववादिनां पक्षे ढकारस्य, धत्ववादिनां पक्षे धकारस्य, तदनन्तरं वस्य मस्य च द्वित्वविकल्पात्, एवं खलु। यणः मयो द्वे वाच्ये इत्यादि वार्तिकद्वारा 16 रूपाणि आहत्य अत्र भवन्ति। तानि 16 रूपाणि अपि अस्माभिः क्रमशः अत्र साधितानि। ततः तत्र ऐधिषि, ऐधिष्वहि, ऐधिष्महि इत्यादीनि अन्यानि अपि रूपाणि तत्र साधितानि। तत्र लुङ्लकारस्य विशेषः एतावान् अस्माभिः अस्मिन् पाठे पठितः। ततः लुङ्प्रक्रिया अत्र आत्मनेपदप्रकरणस्य एधधातोः साधिता समग्रापि, अपि च गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् अस्माभिः पठिताः। तत्र उक्तं मकारस्य द्वित्वविकल्पात् एतानि 8 रूपाणि एकमकाराणि द्विमकाराणि चेति 16 रूपाणि सम्पन्नानि इत्यर्थः। ऐधिषीति लुङः इडादेशः च्लिः सिच इडागमः आट् वृद्धिः वहिमह्योस्तु च्लेः सिचि इडागमे आटि वृद्धौ ऐधिष्वहि ऐधिष्महि इति रूपे इति लुङ् प्रक्रिया। नाम एवं रीत्या लुङ्लकारः तत्र सम्पन्नः भवति इति भावः। एतावान् विशेषः गते पाठे सम्पन्नः। अयं च भुवादिप्रकरणस्य अस्माकं क्रमे 46 पाठः आसीत्। अधुना तावत् भुवादिप्रकरणस्यास्य अस्माकं क्रमे
सप्तचत्वारिंशः पाठः अग्रे आरब्धो भवति। अत्र किं कथयति व्याख्याता इति आदौ पश्यामः। कथयति ऐधिष्यत इति, नाम इतः अग्रे अधुना लृङ्लकारस्य प्रक्रिया आरब्धा भवति। तस्य रूपाणि मूले उक्तानि सन्ति। पश्यन्तु, ऐधिष्यत इत्युक्तम् अस्ति। तत्र कथयति लृङः तादेशः। लृङ्लकारविधायकं सूत्रम् अस्माभिः पूर्वं पठितं वर्तते, अथवा लृङ् प्रत्ययविधायकं सूत्रं। किं तद्? लृङ् निमित्ते लिङ् निमित्ते लृङ् क्रियातिपत्तौ, लिङ् निमित्ते लृङ् क्रियातिपत्तौ इति। एधधातोः लृङ् इति प्रत्ययः। कथयति तादेशः, लृङ् इत्यस्य स्थाने त इति आदेशः। तर्हि तत्र एध् ता इति आयाति। स्य इति विकरणप्रत्ययः अग्रे कथयति स्यः, नाम लुङ् लिङ् लृङ् लुङ् लिङ् लुङ् लङ् लृङ् क्षवडुदात्तः इत्यनेन सूत्रेण स्य इति विकरणप्रत्ययः। का स्थितिः? एध् स्य ता इट्, नाम स्य इत्यस्य इडागमः एध ईस्य ता। आट् नाम अजादिः धातुः, अतः आडागमः अपि अत्र भवति लुङ् लुङ् लृङ्षु। सम्यक्। आ एध इ स्य त वृद्धिः। ऐध इ स्य त ऐधिष्यत् ऐधिष्यत षत्वम्। ऐधिष्यत नाम आदेशप्रत्यययोः इत्यनेन षत्वं भवति। ऐधिष्यत इति रूपं सिद्धं भवति। सम्यक्। ततः द्विवचने ऐधिष्येतां मूल्यरूपं दत्तं खलु। ऐधिष्येतां कथयति आतां स्यः, नाम आताम् इति प्रत्ययः भवति। एध आतां स्यः, स्यतासि लुलुटोः। एध स्य आताम् इट्, एध इ स्य आतां। सम्यक्। आकारस्य इय केन? आतोङितः इत्यनेन, एवं किल? एध इ स्य इय तां। सम्यक्। आदगुणः नाम स्य इय इत्यस्य च, नाम स्य इत्यस्य अकारः, इय इत्यस्य च इकारः, अनयोः गुणः, एवं खलु? एध इ स्ये, एवं खलु? स्य स्ये य, इय इत्यस्य य अपि अवशिष्यते खलु? स्येय आताम्। एतादृशप्रक्रियासु यदि अस्माकं सम्भ्रमः कश्चन जायते तर्हि लेखनीया, यतोहि प्रक्रियाम् अहं मन्दमेव वदन् भवामि, अतः भवन्तः लेखितुं शक्नुमः। सर्वं न लेखनीयं तर्हि मुख्यांशं तु लेखितुं शक्नुवन्ति भवन्तः, स्पष्टतया तत्र अवगमनं भवति। अस्तु। अथवा बुद्धौ यदि पठित्वा एव सर्वं ज्ञायते तर्हि तु क्लेशः नास्ति। अस्तु। आदुगुणः यलोपः, नाम तत्र इय इति आदेशः यः कृतः तस्य यः य, तस्य लोपः भवति। कुतः? तामः तकाररूपः वल् परतः वर्तते, अतः लोपो विर्वल् इत्यनेन यलोपः भवति। सम्यक्। अतः एध् किमायातम्? एधि ऐ वृद्धिरपि नैव, आडागमः तु एतावता न कृतः वर्तते। अस्तु। एधि स्ये ताम् इति लब्धम्। आट् आ एधि स्येतां वृद्धिः आटश्च इत्यनेन। ऐधि स्येतां षत्वम्। ऐधिष्येतां तदेव रूपं मूले अस्ति। ऐधिष्येताम् इति मूले अग्रिमं रूपम् अस्ति ऐधिष्यन्त। व्याख्याता अपि तत्र कथयति ऐधिष्यन्तेति। कथयति झावयवझकारस्य अन्तादेशः, एवं खलु? नाम झ इति प्रत्ययः विधीयते, तस्य झकारस्य अन्त् इति आदेशः। सम्यक्। नाम आदौ
लुङ् प्रत्ययः लृङ् प्रत्ययः भवति एधधातोः तस्य स्थाने झ इति आदेशः तस्य स्थाने तस्य झकारस्य अन्तादेशः का स्थितिः जाता एध अन्ता स्यः नाम स्यदासि लुट्टो इति शप्पं इति विकरणप्रत्ययः एध स्या अन्ता सम्यक् ततः इडागमः एध इ स्या अन्ता आडागमः आ एध इ स्य अन्त वृद्धिः ऐध इ स्य अन्त ऐधिष्यन्त षत्वम् आदेशप्रत्यययोः इत्यनेन ऐधिष्यन्त इति रूपं तत्र सिद्धं भवति सम्यक् अग्रे ऐधिष्यथाः इति प्रथमपुरुषस्य रूपाणि अस्माभिः साधितानि ऐधिष्यत ऐधिष्येताम् ऐधिष्यन्त इत्येवं रीत्या इमानि रूपाणि अस्माभिः साधितानि इदानीं तत्र मध्यमपुरुषस्य एकवचनस्य रूपम् उच्यते ऐधिष्यथाः इति कथं पश्यन्तु तत्र थास् अर्थात् एधधातोः थास् प्रत्ययः एध थास् सम्यक् ततः स्यः एध स्य थास् इडागमः स्य इत्यस्य इडागमः एध इ स्य थास् आडागमः नाम आडजादीनाम् इत्यनेन आ एध इ स्य थास् नैव आ एध इ स्य थास् आं सम्यगेव वृद्धिः आटश्च ऐध इ स्य थास् ऋत्वविसर्गौ ऐधिष्यथास् इति आगतं खलु षत्वमपि कर्तव्यं खलु ऐधिष्यथास् तदनन्तरं थास् इत्यत्र यः सकारः तस्य ऋत्वं विसर्गश्च ऐधिष्यथाः इति रूपं मध्यमपुरुषस्य एकवचने अत्र भवति सम्यक् द्विवचने ऐधिष्येथाम् यथा ऐधिष्येताम् इति साधितं खलु तद्वत् ऐधिष्येथाम् इत्यपि आथाम् एध आथाम् स्यः एधस्य आथाम् इट् एध इ स्य आथाम् सम्यक् आकारस्य इय एध इय स्य आथाम् नैव इडागमं यावत् का स्थितिः जाता एध इ स्य आथाम् आकारस्य नाम आथाम् इत्यत्र यः आ अस्ति तस्य आतोङितः इत्यनेन तत्र इ आदेशः एध इ स्य इय थाम् सम्यक् आदुगुणः एध इ स्येयथाम् यलोपः एध इ स्येथाम् एधिस्येथाम् आडागमः आ एधिस्येथाम् वृद्धिः ऐधिस्येथाम् षत्वम् ऐधिष्येथाम् इति रूपं मध्यमपुरुषस्य द्विवचने सिद्ध्यति बहुवचने ऐधिष्यध्वम् इति अस्ति सम्यक् तत्र कथयति ध्वम् अर्थात् एधध्वम् स्यः एध स्यध्वम् इडागमः एध इ एध इ स्य ध्वम् आट् आ एध इ स्य ध्वम् वृद्धिः ऐध इ स्य ध्वम् ऐधिस्यध्वम् षत्वम् ऐधिष्यध्वम् इति रूपं मध्यमपुरुषस्य बहुवचने सिद्धं भवति उत्तमपुरुषे ऐधिष्ये इति रूपं तत्र मूले दृश्यते सम्यक् तत्र कथयति
इडादेशः नाम लृङः स्थाने इट् इति आदेशः। एध इ स्या एध स्या इ इडागमः नाम स्य इत्यस्य इडागमः। एध इ स्या इ षत्वम् एवं खलु। एधिष्य इ आदुगुणः एधिष्ये आडागमः अपि अत्र स्मर्तव्यः। वृद्धिश्च ऐधिष्ये इति रूपम् उत्तमपुरुषस्य एकवचने भवति। सम्यक्। ततः तत्र अग्रे उच्यते वहि मह्योस्तु स्यः इति। नाम वहि महि इत्येतद्वयं यद् वर्तते अनयोः तु स्यः नाम इति स्यः इति विकरणप्रत्ययः भवति। इट् नाम वहि महि च प्रत्ययः परतः भवति। एध वहि एध महि स्यः एध स्य वहि एधस्य महि इडागमः स्य इत्यस्य एध ईस्य वहि एध ईस्य महि अतो दीर्घो ञै एवं खलु। नाम स्य इत्यत्र यः अकारः अस्ति तस्य दीर्घः। एध ईस्या वहि एध ईस्या महि आडागमः आ एध ईस्या वहि आ एध ईस्या महि वृद्धिः। सम्यक्। ऐध ईस्या वहि ऐध ईस्यामहि ऐधिस्यावहि ऐधिस्यामहि इति जायते। तदनन्तरं षत्वम् आदेशप्रत्यययोः इत्यनेन ऐधिष्यावहि ऐधिष्यामहि इति रूपे इति कथयति व्याख्याता। सम्यक्। तत्र मूले अपि ऐधिष्यावहि ऐधिष्यामहि इत्येवं रीत्या रूपद्वयम् उक्तं दृश्यते। समीचीनम्। अधुना तत्र अग्रे केचन विचाराः इतोपि सन्ति उच्यमानाः। तत्र कथयति व्याख्याता। किं कथयति इति चेत् नाम लृङ्लकारस्य प्रक्रिया समाप्ता। सः न कथयन् अस्ति इति अहं कथयन् अस्मि। नाम लृङ्लकारस्य प्रक्रिया तु समाप्ता, परन्तु कश्चन विशेषः अग्रे उच्यमानः वर्तते। तस्य विशेषस्य कृते नाम किमग्रे उच्यमानं वर्तते इत्येतदर्थं काचित् जिज्ञासा अवतरणिकात्वेन व्याख्यात्रा उपस्थाप्यमानः वर्तते। कथयति ननु एधधातोः अनुदात्तेत्कत्वात् एवं खलु। नाम एधधातुः यः वर्तते सः अनुदात्तेत् वर्तते। अतः एव अस्मात् आत्मनेपदसंज्ञकः प्रत्ययः कृतः खलु। अनुदात्तङित आत्मनेपदम्। एकाचः उपदेशेऽनुदात्तात् इति इणनिषेधः कुतः न स्यात् एवं खलु। एधधातुः अनुदात्तेत् वर्तते। सम्यक्। तस्मिन् अनुदात्तः स्वरः वर्तते धकारोत्तरवर्ती अकारः। स च इतसंज्ञकः वर्तते एवं खलु। यतोहि तस्य च इतसंज्ञकेन उपदेशे जनुनासिक इत्। यतोहि तस्य सः अनुदात्तस्वरः इतसंज्ञकः यदि न स्यात् तर्हि अनुदात्तेत्वं कथं लभ्येत एवं खलु। अनुदात्तेत्वं तस्य वर्तते इति कृत्वा एव आत्मनेपदसंज्ञकः प्रत्ययः अस्माकं सविधे लब्धो भवति वा न वा। नाम आत्मनेपदसंज्ञकः प्रत्ययः एधधातोः भवति इति एतदर्थं तत्र
अत्र विद्यमानः स्वरः अनुदात्तेत् भवति, अतः एव आत्मनेपदसंज्ञकः प्रत्ययः अनुदात्तङ्गितात्मनेपदमिति नियमद्वारा लभ्यते। तर्हि कथयति पश्यन्तु, ननु एतद्धातोः अनुदात्तेत्कत्वात् एका च उपदेशेनुदात्ता। तर्हि अत्र नाम अनुदात्तेत् कः अयं धातुः वर्तते, तर्हि एका च उपदेशेनुदात्तात् इति निषेधः कुतः न प्रवृत्तः? एवं किल, एधिष्यते इति लृट्लकारे न, ततः अपि पूर्वं गच्छन्तु, लुट्लकारः एधिता, एवं खलु, तत्र इटः श्रवणं जातम्, एधिष्यते इति लृटि अपि इटः श्रवणं जातम्। पुनः ऐधिष्ट, लुङि अपि इटः श्रवणं जातम्, ऐधिष्यत इति लृङि अपि इटः श्रवणं जातं। तर्हि एका च उपदेशेनुदात्तात् इत्यनेन इणनिषेधः कुतः न स्यात्? कथयति इत्यत आह, नाम एतादृश तत्र शङ्कायां जातायाम् उच्यते उदात्तत्वादिति मूले पश्यन्तु, उदात्तत्वात् वलादेः इट् इति पश्यन्तु अग्रे किं कथयति। अवधानेन रुचिकरः विषयः एषः श्रोतव्यः। कथयति एधधातुर्यद्यपि अनुदात्तेत्, सावधानतया शृण्वन्तु, एधधातुः यद्यपि अनुदात्तेत् अङ्गीक्रियते, तथापि अनुदात्तस्य इतः लोपे सति, नाम अनुदात्तसंज्ञकः यः अस्ति सः तु अनुनासिकोऽपि वर्तते, अतः एव तस्य उपदेशेजनुनासिकित्यनेन सूत्रेण इतसंज्ञा विहिता मानवः। अनुदात्तस्य इतः लोपे सति परिशिष्टः धातुः न उदात्तः, अवशिष्टः यः धातुः सः तु उदात्तः न इति भावः। एवं खलु, एध इति धातौ धकारोत्तरवर्ती अनुदात्तः वर्तते, अनुदात्तेत् सः धातुः वर्तते, यतः धकारोत्तरवर्ती अकारः यः वर्तते सः अनुदात्तः वर्तते, अतः। एवं खलु, परन्तु अवशिष्टः यः धातुः कः, एध इति, सोऽपि अनुदात्तः अस्ति इति नास्ति, सः तु उदात्तः वर्तते। अतः सः उदात्तः वर्तते इति कृत्वा एव अत्र उदात्तत्वात् वलादेः इट्, नाम तत्र एका च उपदेशेनुदात्तात् इत्यस्य प्रवृत्तिरेव न भवति, यतोहि नायं धातुः अनुदात्तः, अयं तु अनुदात्तेत्, स च न तिष्ठति, तस्य तु लोपः भवति इतसंज्ञात्वात्, तस्य लोपः। अवशिष्टः यः एध धातुः अनुबद्धविनिर्मुक्तस्य एव खलु ग्रहणं क्रियते, अतः यः धातुः एध इति रूपेण अवशिष्टः सः तु उदात्तः भवति, अतः एका च उपदेशेनुदात्तात् इति निषेधः अत्र न प्रवर्तते। आम्, अवशिष्टः यः एध इति भागः अस्ति सोऽपि यदि तत्र अनुदात्तः अभविष्यत् तदा अत्र इटः निषेधः वक्तुं शक्यते स्म, यतः एधाञ्चकृषे इत्यत्र दृष्टं, कृधातुः अनुदात्तः वर्तते, अनुदात्तेत् इति न, अनुदात्तेत् भिन्नः, अनुदात्तश्च भिन्नः, कृधातुः अनुदात्तः वर्तते इति कृत्वा ततः परतः वलादेः आर्धधातुकस्य इडागमः न जातः एधाञ्चकृषे इत्यादिषु। एवं किल, सम्यक्। अतः अत्र सर्वत्रापि इडागमः अस्माभिः श्रुतः। अत्र अग्रे अचिरेण एव कश्चन विशेषः उच्यमानः वर्तते। ततः पूर्वं वयम् एतावता एधधातोः यानि रूपाणि साधितवन्तः तानि एकवारं वदामः सर्वस्मिन्नपि लकारे, लट्लकारः। एधते, एधेते, एधन्ते, एधसे, एधेथे, एधत्वे, एधे, एधावहे, एधामहे। लिट् लकारः 27 रूपाणि अत्र दृष्टानि। एधाञ्चक्रे, एधाञ्चक्राते, एधाञ्चक्रिरे, एधाञ्चकृषे, एधाञ्चक्राथे, एधाञ्चक्रिध्वे, एवं खलु, इणशीध्वं धोङ्गात्। एधाञ्चक्रे, एधाञ्चक्रिवहे, एधाञ्चक्रिमहे। लोट् लकारः तत्र
एधिता क्षन्तव्यः लुट् लकारः एधिता एधितारौ एधितारः एधितासे एधितासाथे एधिताध्वे एधि एध एधिताहे एधितास्वहे एधितास्महे इति लुट् लकारे रूपाणि साधितानि। तदनन्तरं लृट् लकारः एधिष्यते एधिष्येते एधिष्यन्ते एधिष्यसे एधिष्येथे एधिष्यध्वे एधिष्ये एधिष्यावहे एधिष्यामहे। सम्यक्। तदनन्तरम् आयान्तु लृट् लकारं नैव लोट् लकारं प्रति एधताम् एधेताम् एधन्तां। सम्यक्। एधस्व एधेथाम् एधध्वम् एधै एधावहै एधामहै एवं रीत्या लोट् लकारे रूपाणि अस्माभिः दृष्टानि। अनन्तरं लङ् लकारे एवं खलु ऐधत ऐधेथाम् ऐधेताम् ऐधन्त ऐधथाः ऐधेथाम् ऐधध्वम् ऐधे आमां सम्यक् ऐधे ऐधावहे ऐध ऐधावहि ऐधामहि यतोहि अयं ङिल्लकारः अतः एत्वं न भविष्यति। सम्यक्। इदानीम् आयान्तु विधिलिङ्लकारं प्रति एधेत एधेयाताम् एधेरन् एधेथाः एधेयास्थां नैव एधेयाता एधेयाथाम् एवं खलु एधेध्वम्। ततः मध्यमपुरुषे एधे नैव उत्तमपुरुषे एधेय एधेवहि एधेमहि। सम्यक्। इदानीम् आशीर्लिङ्लकारं प्रति आगच्छामः एधीशीष्ट एधीशीयास्ताम् एधीशीरन् एधीशीष्ठाः एधीशीयास्थाम् एधीशीध्वम् एधीशीय एधीशीवहि एधीशीमहि एवं रीत्या उत्तमपुरुषस्य रूपाणि तत्र दृष्टानि। इदानीं तत्र लुङ्लकारस्य रूपाणि वदामः ऐधिष्ट ऐधिषाताम् ऐधिषत आत्मनेपदेश्वनतः एवं खलु ऐधिष्ठाः ऐधिषाथाम् ऐधिध्वम् ऐधिध्वं रूपद्वयं विकल्पेन पठितं। सम्यक्। ऐधिषि ऐधिष्वहि ऐधिष्महि एवं रीत्या उत्तमपुरुषस्य च रूपाणि इमानि दृष्टानि। लृङ्लकारे ऐधिष्यत ऐधिष्येत् ऐधिष्येताम् ऐधिष्यन्त ऐधिष्यथाः ऐधिष्येथाम् ऐधिष्यध्वम् ऐधिष्ये ऐधिष्यावहि ऐधिष्यामहि इति इमानि च रूपाणि तत्र दृष्टानि। समीचीनम्। एवं च एकः धातुः अस्माभिः परस्मैपदी भू इति धातुः अपरः च आत्मनेपदी एध इति धातुः अस्माभिः तत्र पठितः। समीचीनम्। इदानीं तत्र वयम् अग्रे किं कथयन् अस्ति व्याख्याता तत् पश्यामः। एतावता अस्माभिः ज्ञातम् एध इति धातुः अनुदात्तेत् वर्तते अनुदात्तः तु नास्ति। धातूनाम् अनुदात्तेत् इत्याख्यः धर्मः एकः भिन्नः विषयः धातुः अनुदात्तः इति च अयं विषयः भिन्नः। सम्यक्। अतः तत्र उच्यते कथयति नाम अग्रे किं कथयति ननु कतिपये धातवः पाणिनिना अनुदात्ताः उच्चारिताः इति कथम् इदानीन्तनैः अवगन्तव्यम् इत्यत आह। एवं खलु नाम ये धातवः अनुदात्ताः पाणिनिना उच्चारिताः सन्ति ते इदानीन्तनैः अस्मदादिभिः कथं वा अवगन्तुं शक्यते। किम् अद्यतनधातुपाठेषु अनुदात्तस्य चिह्नविशेषः दृश्यते वा न खलु।
अथवा धातुपाठस्य पाठः अनुदात्तस्वरप्रकारेण भवति वा? न खलु। सामान्यम् उच्चारणं कुर्वन्ति सर्वेपि, वा न वा? वैदिकम् अनुदात्तस्वरोच्चारणं यद् वर्तते तदुच्चारणपूर्वकं धातुपाठः क्व अद्य पठ्यमानः वर्तते, वा न वा? गुरुकुलेषु अपि क्व तथा सूक्ष्मतया अत्र स्वरविवेकः क्रियमाणः वर्तते। तदेव कथयति, ननु कतिपयधातवः पाणिनिना अनुदात्ताः उच्चारिताः इति कथमिदानीन्तनैः अवगन्तव्यं, नाम अस्मदाभिः कथं तदवगन्तुं शक्यते इत्यतः प्रसङ्गादिति मूले पश्यन्तु, प्रसङ्गात् अनुदात्ताः सङ्गृह्यन्ते इति। प्रसङ्गात्, प्रसङ्गवशात्, प्रसङ्गः नाम कः अत्र कथयति, स्मृतस्य उपेक्षा अनर्हत्वम् इति। तत्र स्मृतस्य उपेक्षा अनर्हत्वं प्रसङ्गः इति, नाम स्मृतः यः विषयः तस्य उपेक्षायै अनर्हत्वं भवति। अनर्हस्य भावः अनर्हत्वं, नाम स्मृतः यः विषयः वर्तते तस्य उपेक्षा न कर्तव्या, तस्य अपेक्षां पुरस्कृत्य तस्य तत्र सत्वं विद्यमानत्वम् अथवा कथनं प्रसङ्गः इत्युच्यते इति अत्र व्याख्यात्रा उच्यमानं वर्तते। नाम पूर्वमुक्तवान् अस्ति किम्, अनुदात्तास्तु अनुपदमेव सङ्कलयिष्यन्ते इति पूर्वं विषयः स्मृतः आसीत्, भवन्तः स्मरेयुः। एतद्धातु नाम प्रायः एकाच उपदेशे अनुदात्तात् इत्यत्र पश्यन्तु, तत्र एधाञ्च कृषे इत्यस्य आरम्भे उक्तवान् आसीत्, मूले एव उक्तवान् आसीत् ग्रन्थकारः, किम्, अनुदात्ताश्च अनुपदमेव सङ्ग्रहीष्यन्ते, नाम अनुदात्ताः ये वर्तन्ते ते तु अनुपदमेव सङ्कलयिष्यन्ते, तेषां सङ्कलनं करिष्यते। तद् अधुना अत्र क्रियमाणं वर्तते। तदेव च कथयन्नस्ति, प्रसङ्गात् अनुदात्ताः सङ्गृह्यन्ते, नाम पूर्वं मया एते अनुदात्ताः स्मृताः नाम के भवन्ति इति उक्तं, परन्तु तेषां सङ्ग्रहणम् अधुना क्रियते इति भावः। सम्यक् कथयति, पाणिनिपठितानाम् अनुदात्तधातूनां तदानीन्तनशिष्यपरम्परया आनुनासिक्यवत् इदानीं ज्ञानं सम्भवति इति भावः। प्रतिज्ञानुनासिक्याः पाणिनीयाः इति ग्रन्थारम्भे पठितं खलु। एवमेव प्रतिज्ञानुनासिक्याः प्रतिज्ञानुदात्ताः पाणिनीयाः, एवं खलु इत्यपि वक्तुं शक्यते, एवं खलु। तदेव पाणिनिं पठितानाम् अनुदात्तधातूनां तदानीन्तनशिष्यपरम्परया, तदा या शिष्यपरम्परा आसीत्, आनुनासिक्यवत्, तैः तत्र आनुनासिक्यम् आचर्यते स्म तद्वत्, एध् इत्यत्रधकारोत्तरवर्ति अकारः अनुनासिकोऽपि वर्तते स्म, अनुनासिकोऽपि वर्तते, अतः उपदेशजनुनासिक इत्यनेन अत एव तस्य अकारस्य इति संज्ञा भवति खलु। अतः तदा तत्र उच्चारणं नाम तस्मिन् समये एधौ वृद्धौ एवं रीत्या अनुनासिकत्वेन उच्चारणं क्रियते स्म। कथयति, अनुनासिक्यवत् इदानीं ज्ञानं सम्भवति, अधुना ज्ञानं तत्र सम्भवति इति भावः। तर्हि अधुना कथं ज्ञानं सम्भवति इति चेत् सङ्कलनं कृतं वर्तते, नाम परम्परया, पाणिनीयशिष्यपरम्परया एते धातवः अनुदात्ताः वर्तन्ते इत्यपि परम्परया एव अस्माभिः ज्ञातं वर्तते। यतः क्व कः वर्णः अनुनासिकः भवति इति पाणिनीयशिष्यपरम्परया अस्माभिः एतावता ज्ञातं भवति। तद्वत् एते धातवः अनुदात्ताः वर्तन्ते, अयमपि विषयः अस्माभिः परम्परया ज्ञातो भवति इति भावः। सम्यक् अग्रे उच्यते।
ऊर्ध्वदन्तैः इति नाम कारिकाः वर्तन्ते। आसाङ्कारिकाणां भवद्भिः एकस्मिन् फलके विलिख्य स्वकीयस्य प्रकोष्ठस्य भित्तौ स्थापनं कृतं स्यादेव। प्रायः केभ्यश्चित् दिनेभ्यः पूर्वम् अथवा केभ्यश्चित् पाठेभ्यः पूर्वम् इदं कार्यं कर्तुम् अहं भवतां सविधे तत्र नाम भवतः स्मारितवान् आसम्। अधुना आसाङ्कारिकाणां पठनवेला समुपस्थिता वर्तते। अतः एकैकामपि कारिकां वयं पठिष्यामः। आसां कारिकाणाम् अवगमनेन अवधानेन च वयम् आसाङ्कारिकाणाम् अवगमनं कुर्मः। किं वदन्नस्मि, आसाङ्कारिकाणाम् अवगमनेन अस्माकम् अयं विवेकः अपि भविष्यति यत् तत्र समग्रे अपि धातुपाठे के धातवः अनुदात्ताः वर्तन्ते इति भावः। अपि च अनुदात्ताः के सन्ति इति वयं ज्ञानम् आभिः कारिकाभिः करिष्यामः, न तु अनुदात्तेतः के वर्तन्ते इति ज्ञानं करिष्यामः। तस्य ज्ञानमपि भवति, परन्तु तस्य ज्ञानं शिष्यपरम्परया भवति। सम्यक्। अनुदात्तेतः ये धातवः वर्तन्ते तेषां तस्य अनुदात्तस्य इतसंज्ञा भवति। कुतः? यतः सः अनुनासिकोऽपि भवति, अतः एव उपदेशे अनुनासिक इत्यनेन इतसंज्ञा सम्भवति, नान्यथा। परन्तु अयम् अनुदात्तधर्मः यः धातूनां पठ्यमानः वर्तते सः इतसंज्ञकः यः अनुदात्तः तस्य विषयेन उच्यमानं वर्तते। परन्तु यः धातुः अनुदात्तः वर्तते सः अनुदात्तस्वरः तस्मिन् धातौ तिष्ठति इति अस्माभिः पठ्यमानं वर्तते। तस्य परिणामः कः? एकाच उपदेशेऽनुदात्तात्। नाम सः धातुः एकाच वर्तते यदि, तर्हि ततः परतः वलादेः आर्धधातुकस्य इडागमः न भवति इत्येवं तत्र परिणामः भवति। स च परिणामः अस्माभिः अग्रे पठनीयः। नाम तस्य च अस्माभिः अग्रे लाभः अनुपदमेव अनुभविष्यते। अस्तु, कारिकाः अत्र वर्तन्ते। प्रथमतया अहं प्रथमां कारिकां पठामि। प्रथमा च कारिका वर्तते एवं: शक्ल पचमुच ऋच वच विच सिच प्रच्छित्यज निजिर्भजः भंज भुज भ्रस्ज भस्ज यज युज रुजरंज विजिर स्वंज संज सृजः। एवं नैव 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 इतः अपि पूर्वम् अन्या कारिका, प्रथमा कारिका तु मया न पठिता, अहं तु द्वितीयामेव पठितवान्। प्रथमा कारिका अस्ति ऊर्ध्वदन्ते। व्याख्याता अपि तत्र इङ्गितं कुर्वन् अस्ति खलु, ऊर्ध्वदन्तैः इति। ततः पठामि पुनः। ऊर्ध्वदन्तैर्यौतिरुक्षुणु शीं स्नोनोक्षु श्विडीं षिभिः वृङ्भ्यां च विनैकाचो जन्तेषु निहिताः स्मृताः इति प्रथमा कारिका। पश्यन्तु, इमाः कारिकाः याः वर्तन्ते किल, सरले अनुष्टुप् छन्दसि रचिताः वर्तन्ते। भट्टोजिदीक्षितस्य एव एषा रचना वर्तते, परन्तु युक्त्या सः रचितवान् अस्ति। पश्यन्तु, प्रथमां कारिकां पुनः पादशः स्वीकुर्मः। ऊर्ध्वदन्तैर्यौतिरुक्षुणु, एतावता एकः पादः 8 स्वराक्षरात्मकः सम्पन्नतां गच्छति। शीं स्नोनोक्षु श्विडीं षिभिः इति द्वितीयः पादः। शीं स्नोनोक्षु श्विडीं षिभिः। तृतीयः पादः अवलोक्य वृङ्भ्यां च विनैकाचो। चतुर्थः पादः जन्तेषु, नाम तत्र पूर्वरूपमस्ति, जन्तेषु निहताः स्मृताः। एवं रीत्या भवतु। व्याख्याता एतां कारिकां, प्रथमां कारिकाम् अन्वयमुखेन व्याख्याति। तत्र कथयति: अजन्तेषु धातुषु, तत्र अजन्तेषु इति
चतुर्थे पादे पदं पश्यामः खलु वयम् अजन्तेषु धातुषु ऊदन्तैः रुदन्तैः धातुभिः विना प्रथमं पादं पश्यन्तु ऊदृदन्तैः तृतीया विभक्तिः अस्ति अन्वयः क्व विना इत्यत्र अन्वयः वर्तते तत्र अन्वयः वर्तते अतः तत्र अजन्तेषु धातुषु ऊदन्तैः रुदन्तैः धातुभिः विना अग्रे यूरु क्षुणु शीं स्नु नु क्षु श्वी डीं षि एतैः धातुभिः विना एतैश्च धातुभिः विना एवं खलु तृतीया अस्ति पश्यन्तु ऊदृदन्तैः तृतीया विभक्तेः बहुवचनम् एवं खलु तदनन्तरं तदेव यूरु यूरु नाम यु इत्यनेन यौति यौति इत्यनेन यु ष्टिपानिर्देशः वर्तते रु शब्दे तदनन्तरं क्षुणु शीं स्नु नु क्षु श्वी डीं षिभिः अत्र एतद् एकं पदं वर्तते नाम पदच्छेदमादौ सम्यक्तया पश्यामः ऊदृदन्तैः इति एकं पदं तृतीयाविभक्तेः बहुवचनान्तं भवति यौतिरुक्षुणु शीं स्नु नु क्षु श्वी डीं षिभिः इति द्वितीयं पदं तृतीयान्तं वर्तते व्रीभ्यां च विना विनायोगे तृतीया सम्यक् विना इत्यस्य च सम्बन्धः एतैः त्रिभिः अपि तृतीयान्तैः पदैः सह वर्तते सम्यक् कस्य सम्बन्धः विना इत्यस्य सम्बन्धः अतः ऊदृदन्तैः विना यौतिरुक्षुणु शीं स्नु नु क्षु श्वी डीं षिभिः विना सम्यक् ततश्च व्रीं व्रीभ्यां च विना एवं रीत्या अन्वयः अत्र अवगन्तव्यः एकाचः अजन्तेषु निहिताः स्मृताः इत्यस्य अर्थः अग्रे वक्ष्यते पुनः पश्यन्तु इदानीं व्याख्यातारम् अजन्तेषु धातुषु नाम अजन्ताः सन्ति ये केऽपि धातवः तेषु ऊदन्तैः नाम अजन्तेषु ये ऊकारान्ताः नाम दीर्घ ऊकारान्ताः ये वर्तन्ते तैः रुदन्तैः नाम दीर्घऋकारान्ताः सन्ति ये धातवः तैः विना नाम तान् विहाय नाम ऊकारान्ताः ये सन्ति अजन्तेषु तान् विहाय ऋकारान्ताः ये सन्ति धातवः तान् विहाय धातुभिः विना यु रु क्षुणु यु अपि अजन्तः अस्ति रु अपि अजन्तः अस्ति क्षुणु अपि अजन्तः अस्ति शीं अपि अजन्तः अस्ति यतोहि ङकारस्य इतसंज्ञा भवति शी इत्येव अवशिष्यते स्नु अपि अजन्तः वर्तते नु अपि अजन्तः वर्तते क्षु अपि अजन्तः वर्तते श्वी अपि अजन्तः वर्तते डीङ् अपि अजन्तः वर्तते तत्र ङकारस्य इतसंज्ञा भवति डी इति अवशिष्यते षि इत्यपि अजन्तः वर्तते कथयति एतैः धातुभिः विना नाम एतान् धातून् विना अपि सम्यक् अथवा एतान् धातून् विहाय अपि पुनः तृतीयपादे व्रीं व्रीम्भ्याञ्च अजन्तेषु पुनः धातुद्वयं सङ्कलितं व्रीं वृञ् वृङ् अर्थात् वृ इति धातुः अजन्तः अस्ति वृञ् अर्थात् वृ इत्येव धातुः अजन्तः वर्तते अनुबन्धभेदः अस्ति तावदेव आभ्याञ्च विना अन्ये एकाचः नाम एतां धातून् त्यक्त्वा नाम समग्रे अपि धातुपाठे उपद्विसहस्रं धातवः ये वर्तन्ते तेषु धातुषु एतान् धातून् त्यक्त्वा ये केऽपि ऊकारान्ताः वर्तन्ते ये केऽपि ऋकारान्ताः वर्तन्ते यु रु क्षुणु शीं स्नु नु क्षु श्वी डी श्री एते च ये धातवः वर्तन्ते पुनः व्रीं व्रीं एते च एतच्च धातुद्वयं यद् वर्तते एतान् सर्वान् अपि धातून् विहाय अन्ये ये केऽपि अन्ये एकाचः अजन्तधातवः न अन्ये ये केऽपि अजन्ताः धातवः अजन्ताः च ये वर्तन्ते यथा कृ धातुः एदहञ्च कृषे इत्यत्र दृष्टः कृ इति अजन्तः स च एतेषु नान्तर्भवति केषु उदृदन्तेषु एवं यः कोऽपि अजन्तः धातुः वर्तते सः एतेषु न भवेत् ये अत्र परिगणिताः धातवः निहताः
निहिताः अर्थात् अनुदात्ताः, अर्थात् इति न कथयति व्याख्याता, सा तस्य शैली वर्तते। निहिताः नाम अनुदात्ताः स्मृताः इति। तर्हि पश्यन्तु, लघुना उपायेन सङ्कलनं क्रियमाणं वर्तते। अस्माभिः येषां धातूनां तत्र निषेधः उक्तः ते एव स्मर्तव्याः। ततः अवशिष्टाः ये केऽपि सन्ति अजन्तेषु ते अनुदात्ताः वर्तन्ते। एते तु उदात्ताः एव सन्ति। एते धातवस्तु उदात्ताः एव वर्तन्ते, अन्ये सर्वेपि अनुदात्ताः वर्तन्ते। तर्हि पश्यन्तु, एतेषु कृधातुः अपि नान्तर्भवति, सः अनुदात्तः वर्तते। अत एव एधाञ्च कृषे इत्यत्र कृधातोः परतः वलादेः आर्धधातुकस्य इडवलादेः इत्यनेन सूत्रेण इडागमः न जातः। सम्यक् इति अत्र विशेषः वर्तते। एवं खलु? अग्रे कथयति, किं कथयति चेत्, पाणिनीयशिष्यपरम्परया ज्ञाताः इत्यर्थः। नाम मया तु सङ्कल्यन्ते। भट्टोजिदीक्षितस्य अभिप्रायः नाम मया तु सङ्कलनं क्रियते, परन्तु मयापि कथं ज्ञाताः नाम एतान् विहाय अन्ये ये एकाचः अजन्ताः वर्तन्ते, अजन्तेषु नाम स्वरान्तेषु ते अनुदात्ताः भवन्ति इति पाणिनीयशिष्यपरम्परया अस्माभिः ज्ञातं वर्तते। सूत्रकारेण तस्य शिष्याय, तस्य शिष्येण तस्य शिष्याय, एवम् अग्रे अग्रे एतावत् पर्यन्तम् अस्माभिः इदं ज्ञातं वर्तते इति भावः। सम्यक्। ततः तर्हि एतावता अतीव लघुना उपायेन अजन्तेषु तु सर्वेपि धातवः स्पष्टाः जाताः लघुना उपायेन। नाम के धातवः तत्र अनुदात्ताः वर्तन्ते। तर्हि ये अनुदात्ताः न सन्ति अजन्तेषु एकाचः, ते एव स्मर्तव्याः अस्माभिः। ते च अस्यां कारिकायां सन्ति तावदेव। एतान् विहाय ये अन्ये वर्तन्ते अजन्ताः एकाचः, ते सर्वेपि अनुदात्ताः वर्तन्ते, यथा कृधातुः। तद्वत् अन्येपि बहवः सन्ति। अतः पश्यन्तु कथं लघुना उपायेन इदं साधितम् अत्र। अतीव चातुर्येण एकां कारिकां निर्माय सर्वं साधितं। परन्तु हलन्तेषु किञ्चित् सङ्कलनम् अधिकम् अस्ति, तत्र परिश्रमः अधिकः वर्तते। अतः तदेव कथयति किम्, अतः हलन्तेषु अनुदात्तान् धातून् परिगणयति। एवं खलु? अत्र स्मर्तव्यं किम्, अजन्तेषु तु धातुषु, नाम एका स्पष्टता अत्र कर्तव्या अवधानेन। किम्, अजन्तेषु तु धातुषु ये अनुदात्ताः न सन्ति ते अल्पाः वर्तन्ते। सम्यक्। अतः तेषां कारिकायां परिगणनं कृतं, नाम एते उदात्ताः वर्तन्ते। एतान् विहाय अन्यः यः कोऽपि धातुः अजन्तः दृश्यमानः वर्तते सः अनुदात्तः इति चिन्तनीयम्। हलन्तेषु विपरीतम् अस्ति। हलन्तेषु अनुदात्ताः ये वर्तन्ते ते केचन एव वर्तन्ते, अन्ये सर्वेपि उदात्ताः वर्तन्ते। अतः हलन्तेषु अत्र अनुदात्तानां सङ्कलनं कृतम्। एवं खलु? हलन्तेषु अनुदात्तानां सङ्कलनम् एतैः कारिकाभिः, एताभिः अग्रे विद्यमानाभिः कारिकाभिः कृतं वर्तते। अत्र ये अग्रे पठिष्यमाणासु कारिकासु ये धातवः परिगणिताः ते अनुदात्ताः सर्वाः अपि, ते सर्वेपि धातवः अनुदात्ताः। तान् धातून् विहाय अन्ये ये धातवः धातुपाठे वर्तन्ते हलन्ताः ते सर्वेपि किम्, उदात्ताः सन्ति। अतः प्रथमकारिकायां तु उदात्ताः सङ्कलिताः, उक्तञ्च अन्ये ये अवशिष्टाः ते अनुदात्ताः। इतः परं हलन्तेषु अनुदात्ताः सङ्कलिताः, ये अवशिष्टाः भविष्यन्ति ते उदात्ताः इति उच्यते। सम्यक्। तदेव अतः हलन्तेषु अनुदात्तान् धातून् परिगणयति। तदर्थम् अग्रे अस्माभिः इदानीम् एषा कारिका
नाम अग्रे विद्यमानाः कारिकाः अधुना पठनीयाः वर्तन्ते। तत्र द्वितीयां कारिकां प्रति इङ्गितं करोति। कथयति शक्ल् पचमुचिति। मूले पश्यन्तु कारिकां। मूले पठामि कारिकां। शक्ल् पचमुच ऋच वच विच सिच प्रच्छि त्यज निजर्भजः भंज भुज भ्रस्ज मस्जि यज युज रुजरंज विजिर स्वंजि संजस्सर्जः। इयमपि द्वितीया कारिकापि अनुष्टुवृत्ते एव वर्तते। पश्यन्तु शक्ल् पच् मुच् रिच् वच् विच् सिच् एतावत्पर्यन्तः एकः पादः। प्रच्छि त्यज निजी प्रच्छि त्यज प्रच्छि त्यज निजिर भजः तथा वा प्रच्छि त्यज निजिर। तर्हि पूर्वं मया सङ्कलनं सम्यक् न कृतं। शक्ल् पच् मुच् रिच् वच् विच् सिच् एवं खलु इति अष्टौ अक्षराणि जातानि खलु। तदनन्तरं आम् पुनः गणयामि। शक्ल् पच् मुच् रिच् वच् विच् सिच् प्रच्छत्यज निजिर् भजः। एवं कथं सम्भवति भो? अथवा सङ्कलनं ममेव सम्यक् नास्ति। पश्यामि। श इति एकम् अक्षरं, क्ल् इति अक्षरद्वयं, प त्रीणि, चमु चत्वारि, च्रि पञ्च, च्व षट्, च्वि सप्त, सि अष्ट। चकारस्यापि तत्रैव परिगणनं भवति। आगच्छन्तु इदानीं प्र इत्यतः। प्र एकं, छ द्वे, त्य त्रीणि, ज्नि चत्वारि, जि पञ्च अथवा जिर् पञ्च, भ षट्, झः सप्त। छन्दोभङ्गः अस्ति वा इति मम भाति। अस्तु, अग्रिम तृतीयपादात् पश्यामः। भञ्ज भुज भ्रस्ज मस्जि यज युज रुज इति अष्टौ मात्राः अग्रे। रञ्ज विजिर् स्वञ्जि सञ्ज सृजः। अत्र सम्यक् अस्ति, परन्तु अत्र एकम् अक्षरं न्यूनं पश्यन् अस्मि। शक्ल् पच् मुच् इति स्यात् अनुष्टुपः कश्चन अन्योऽपि प्रकारः, एवं किल इत्येव मम भाति। अन्यथा मम परिगणने अपि दोषः भवितुम् अर्हति। भवन्तः यदि सः दोषः स्यात् परिष्करिष्यन्ति। अहं सद्यः अग्रे गच्छन् अस्मि। अस्तु, कथयति व्याख्याता एतद् व्याख्याति कारिकायाः व्याख्यानं कुर्वन् अस्ति। कथयति शक्ल् पच् मुच् रिच् वच् विच् सिच् प्रच्छि त्यज निजिर् भज एषां द्वन्द्वः। प्रथमकारिकायाः तत्र प्रथमापङ्क्तिः एकमेव पदं तत्र भवति, द्वन्द्वसमासः तत्र वर्तते इति भावः, एवं खलु। अत्र हलन्तानां कवर्गादिक्रमेण सङ्कलनं कृतं वर्तते, एवं खलु। कवर्गान्ताः, तदनन्तरं चवर्गान्ताः, टवर्गान्ताः, एवं रीत्या सङ्कलनं कृतं वर्तते। सम्यक् कथयति येषां द्वन्द्वः। अग्रे कथयति तत्र कान्तेषु नाम ककारान्तेषु आदौ उच्यते। ककारान्तेषु शक्ल् इति एकः, एवं खलु। तत्र लृ इति स्वरः अन्ते श्रूयते, परन्तु सः तु इतिसंज्ञकः भवति। वस्तुतः शक् इति ककारान्तः एव एषः धातुः वर्तते। अपि च एते सर्वेपि अनुदात्ताः वर्तन्ते। प्रथमायां कारिकायां तु उदात्ताः सङ्कलिताः, तद्भिन्नाः अनुदात्ताः इत्युक्तम्। अत्र अनुदात्ताः सङ्कल्यमानाः वर्तन्ते
एतद्भिन्नाः उदात्ताः समग्रे अपि धातुपाठे इति अस्माभिः अत्र अवधानं कर्तव्यं। तदेव कथयति लुकारः इत् इति कथयति। भाष्ये तु अनुबन्धरहितः पाठः दृश्यते, नाम शक्ल् इत्यस्य अनुबन्धरहितः पाठः भाष्ये दृश्यते। पश्चात् लुदितकरणमपि अस्य दृश्यते धातुपाठेषु इति व्याख्याता कथयन् अस्ति। अस्तु, तर्हि कवर्गेषु एतावन्तः एव। चवर्गेषु के के तदुच्यते। चान्तेषु इति कथयति। पच् शक्ल् एतदनन्तरमेव खलु धातुः सङ्कलितः। पच् मुच् रिच् वच् सिच् एवं खलु तत्र यते पच् मुच् रिच् वच् विच् सिच् इति षट्, नाम चान्तेषु एते षट् अनुदात्ताः भवन्ति। अग्रे कथयति अत्र डुपचष् इत्यस्य एव ग्रहणं प्रसिद्धत्वात्। डुपचष् पाके इति योऽयं धातुः तस्य एव अत्र ग्रहणं वर्तते। कुतः? प्रसिद्धत्वात्। कथयति न तु पचि व्यक्तीकरणे इत्यस्य इत्याहुः, नाम पचि व्यक्तीकरणे इत्यस्य तु ग्रहणमत्र न भवति इति आहुः इति कथयन्ति इति भावः। सम्यक् कथयति मुच्लु मोक्षणे पच धातोः अनन्तरं मुच् इति धातुः अपि पठितः खलु, सः मोक्षणार्थे इत्युच्यते। कथयति इत्यस्यैव ग्रहणं, न तु मुचि कल्पने इति बहुवाधिकस्य, न भुवादिगणे पठितस्य ग्रहणमत्र न भवति, परन्तु मुच्लु मोक्षणे इति गणान्तरे यः धातुः पठितः वर्तते सः एव गृह्यते। मुच् इति दृश्यते खलु मुच् इति, तस्मात् तेन अत्र मुच्लु इति लुदितधातुः एव ग्राह्यः व्याख्यानात्। अग्रे कथयति अविशेषात् सर्वस्य इत्यन्येन विशेषः नोक्तः एवं खलु, स्तिपा वा इका वा निर्देशं कृत्वा विशेषः न ज्ञापितः, अतः सर्वविधस्यापि मुचि कल्कने इति धातुः वा भवतु, मुच्लु मोक्षणे इति वा धातुः भवतु, उभयविधस्यापि चकारान्तस्य धातोः अत्र ग्रहणं भवति इति भावः। छान्तेषु प्रच्छ एकः अस्ति खलु, तत्र पश्यन्तु रिच् वच् सिच् प्रच्छ इति अस्ति खलु अग्रे गत्वा, तत्र छकारान्तेषु एकस्य एव ग्रहणं, नाम अयमेव धातुः प्रच्छज्ञीप्सायाम् इति धातुः अनुदात्तेत वर्तते इति भावः। अग्रे कथयति प्रच्छ इत्यकारः उच्चारणार्थः। मूले प्रच्छ इति उक्तं खलु, एवं किल, तत्र अकारः उच्चारणार्थः वर्तते। शक्ल् पच् मुच् रिच् वच् विच् सिच् प्रच्छ त्यज निजीर्, तथा छन्दसः पूर्तिः क्लिष्टा अस्ति इति भाति, भवतु नाम। अस्तु, णिजिर् इत्यत्र इर् इति संज्ञा वक्ष्यते, एवं खलु, णिजिर् इति श्रूयते खलु। ततः पूर्वं जकारान्तः अपि एकः अस्ति खलु, त्यज इति, सः जकारान्तः वर्तते। सम्यक्। अस्तु, जकारान्तेषु पुनः अपरः कः? णिजिर्। छकारान्तः प्रच्छ इति उक्तः, जकारान्तेषु णिजिर् इति, नाम णिज् इति भवति तस्य इर् इत्यस्य इति संज्ञा अग्रे वक्ष्यते, इर् इति संज्ञा वाच्या इति। जकारान्तेषु अपरः कः वर्तते? भजः, भज इति अस्ति खलु। कथयति भञ्ज भुजि इत्यादि सृज इत्यन्तमेकं पदं जकारान्तेषु अग्रिमे पादे अपि धातूनां सङ्कलनं क्रियमाणं वर्तते। तत्र पश्यन्तु, भञ्ज इत्यतः आगत्य कथयति सृज इत्यन्तम् एकं, सृज एतावत्पर्यन्तम् एकं समग्रमपि एकं पदं वर्तते। अधुना आहत्य, नाम गते पादे अनयोः द्वयोः च पादयोः जकारान्ताः के पठिताः वर्तन्ते इति आहत्य सङ्कलनं कुर्वन्नस्ति। तच्च वयम् अग्रिमे पाठे द्रक्ष्यामः। अधुनातनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्पुण्यैर्महर्षिभिर्हृदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तत्र भ्वादिप्रकरणस्यास्य अस्माकं क्रमे
एषः सप्तचत्वारिंशः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।